श्री कृष्ण कवचम परिपूर्णतमः कृष्णः प्राच्यां मां सर्वदावतु स्वयं गोलोकनाथो मां आग्नेयां दिशि रक्षतु पूर्वब्रह्मस्वरूपश्च दक्षिणे मां सदावतु नैऋत्यां पातु मां कृष्णः पश्चिमे पातु मां हरिः गोविन्दः पातु मां शश्वद्वायव्यां दिशि नित्यशः उत्तरे मां सदा पातु रसिकानां शिरोमणिः ऐशान्यां मां सदा पातु वृन्दावनविहारकृत् वृन्दावती प्राणनाथः पातु मामूर्ध्वदेशतः सदैव माधवः पातु बलिहारी महाबलः जले स्थले चान्तरिक्षे नृसिंहः पातु मां सदा स्वप्ने जागरणे शश्वत् पातु मां माधवः सदा सर्वान्तरात्मा निर्लिप्तः पातु मां सर्वतो विभुः इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं त्रैलोक्यविजयं नाम कवचं परमाद्भुतं मया श्रुतं कृष्णवक्त्रात् प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्थु यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः स च भक्तो वसेद्यत्र लक्ष्मीर्वाणी वसेत्ततः राजसूयसहस्राणि वाजपेयशतानि च अश्वमेधायुतानन्येव नरमेधायुतानि च महादानानि यान्येव प्रादक्षिण्यं भुवस्तथा त्रैलोक्यविजयस्यास्य कलां नार्हन्ति षोडशीं व्रतोपवासनियमाः स्वाध्यायोऽध्ययनं तपः स्नानं च सर्वतीर्थेषु नास्यार्हन्ति कलामपि सिद्धत्वममरत्वं च दासत्वं श्रीहरेरपि यदि स्यात् सिद्धकवचः सर्वं प्राप्नोति निश्चितं स भवेत् सिद्धकवचो दशलक्षं जपेत्थु यः यो भवेत् सिद्धकवचः सर्वज्ञ स भवेत् ध्रुवम् इदं कवचमज्ञात्वा भजेत् कृष्णं सुमन्दधीः कोटिकल्पप्रजप्तोऽपि न मन्त्रसिद्धिदायकः गृहीत्वा कवचं वत्स महीं निक्षत्रियां कुरु त्रिसप्तकृत्वो निःसङ्कः सदानन्दो वलीलया राज्यं देयं शिरो देयं प्राणादेयाश्च पुत्रक एवं भूतं च कवचं न देयं प्राणसङ्कटे इति श्रीकृष्णकवचं समाप्तम्।